इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् देशे आगामि पञ्चवर्षेषु विश्वस्य सर्वाधिक बृहत्तमं खाद्यान्न भण्डारण योजनान्तर्गतं 700 लक्षटनपरिमितं यावत् खाद्यान्न भण्डारण सौविध्यानां निर्माणं क्रियते। प्रधानमन्त्रिणा अद्य छत्तीसगढस्य रायगढे नेशनल थर्मल पावर कॉर्पोरेशन इत्यस्य 1600 मेगावाट परिमितस्य लारा सुपर थर्मल पावर स्टेशन इत्यस्य उद्घाटनं लोकार्पणं च विहितम्। असम सर्वकारेण गतदिने 35-उत्तर-90-शततमस्य वर्षस्य असम मुस्लिम विवाह तलाक पंजीकरणाधिनियमः निरसनाय निर्णयः स्वीकृतः। सर्वकारेण गतवर्षे चीनस्य हांगझौ नगरे आयोजितासु 19 एशिया क्रीडासु एशिया पैरा क्रीडासु च पदक विजेतृभ्यः सशस्त्र बलानां सैन्यकर्मिभ्यः वित्तीय प्रोत्साहन प्रदानाय अनुमतिः प्रदत्ता। अपि च पुरुषाणां हॉकी प्रो लीग इति स्पर्धा मालिकायाम् अद्य ओडिशायाः बिरसा मुंडा क्रीडाङ्गणे भारत ऑस्ट्रेलिया दलयोः स्पर्धा भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् देशे आगामि पञ्चवर्षेषु विश्वस्य सर्वाधिक बृहत्तम खाद्यान्न भण्डारण योजनान्तर्गतं 700 लक्षटन परिमितं यावत् खाद्यान्न भण्डारण सौविध्यानां निर्माणं क्रियते। तेनोक्तं यत् अस्यां बृहत् परियोजनायाम् आगामि वर्षेषु सपाद 1,00,000 रूप्यकाणां व्ययः भविष्यति। प्रधानमन्त्रिणा अद्य नवदिल्ल्यां सहकारिता क्षेत्रस्य विभिन्न परियोजनानां लोकार्पणं शिलान्यासं च विहितम्। श्रीमोदिना सहकारी क्षेत्रे 11 राज्याणां 11 प्राथमिक कृषि ऋण समितिषु पैक्स इत्यस्य विश्वस्य सर्वाधिक बृहत्तमं खाद्यान्न भण्डारण योजनायाः परीक्षण परियोजनायाः उद्घाटनं विहितम्। तेन अस्याः योजनायाः अन्तर्गतं भण्डाराणाम् अन्य कृषि आधारभूत संरचनानां च निर्माणाय देशे 500 यावत् अतिरिक्त पैक्स इत्येषाम् आधारशिलापि संस्थापिता। अस्मिन् अवसरे प्रधानमन्त्रिणा सम्पूर्णे देशे 18,000 प्राथमिक कृषि ऋण समितिषु पैक्स इत्यस्मिन् संगणकीयकरण परियोजनायाः उद्घाटनं कृतम्। अस्याः योजनायाः उद्देश्यं सहकारेण समृद्ध सर्वकारस्य दृष्टिकोणानुरूपं सहकारी क्षेत्राणां स्वरूपं परिवर्तनं लघु सीमान्त कृषकाणां शक्तिकरणम् अस्ति। श्रीमोदिना सहकारी क्षेत्रे विश्वस्य बृहत्तमायाः खाद्यान्न भण्डारण योजनायाः प्रायोगिक योजनायाश्च अपि उद्घाटनं कृतम्। अस्मिन् अवसरे प्रवदता सहकारी मन्त्रिणा अमित शाहेन उक्तं यत् देशे सहकारी क्षेत्रं सुदृढीकरणाय सर्वकारेण नैके प्रमुखोपायाः विहिता। सः अवदत् यत् 18,000 यावत् पैक्स इत्यस्य संगणकीयकरणेन सहकारी क्षेत्रस्य कृषकाणां कृषिक्षेत्राणां च आधुनिकीकरणे सहयोगं भविष्यति। तेनोक्तं यत् 27-उत्तर-2000 वर्षपर्यन्तं देशे 100% खाद्यान्न भण्डारणं भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उद्घोषितं यत् तस्य सर्वकारस्य लक्ष्यम् अस्ति यत् देशस्य अन्नदातॄन् ऊर्जा प्रदातृषु परिवर्तनम्। लक्ष्यमिदं प्राप्तुं सर्वकारः कृषकाणां रिक्त कृषि क्षेत्रे अप्रयुक्त स्थले लघु सौर संस्थानानां स्थापनायै सहयोगं प्रयच्छति। प्रधानमन्त्रिणा अद्य छत्तीसगढे प्रायः 35,000 कोट्यावत् रूप्यकाणां 10 परियोजनानाम् आभासीय माध्यमेन लोकार्पणं शिलान्यासं च विहितम्। दृश्यश्रव्य परान्तर्जालीय माध्यमेन कार्यक्रमं सम्बोधयता श्रीमोदिना उक्तं यत् सर्वकारः सौरोर्जा माध्यमेन देशस्य विद्युदावश्यकतानां पूर्तिं समेत्य नागरिकाणां विद्युद्देयमूल्यम् अपि शून्यं कर्तुं प्रयासरतो वर्तते। तेन सविस्तरं प्रतिपादितं यत् अस्योद्देश्याय प्रधानमन्त्री सूर्यगृह योजना समारब्धा, यया प्रत्येकं गृहं सौरोर्जा सञ्चालितावास रूपेण परिवर्तयिष्यते। प्रधानमन्त्रिणा अद्य छत्तीसगढ़ येषां परियोजनानाम् उद्घाटनं लोकार्पणं च विहितं तासु
रायगढ़े नेशनल थर्मल पावर कॉर्पोरेशन इत्यस्य 1600 मेगावाट परिमितस्य लारा सुपर थर्मल पावर स्टेशन इत्यस्य राजनंद गांव मंडले प्रायः 450 यावत् प्रहल क्षेत्रे सौरोर्जा परियोजना, तिस्रः कृष्णांगार प्रबंधन परियोजनाः च सम्मिलिताः सन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः गतवर्षे चीनस्य हांगझौ नगरे आयोजितासु 19 एशिया क्रीडासु एशिया पैरा क्रीडासु च पदक विजेतृभ्यः सशस्त्र बलानां सैन्यकर्मिभ्यः वित्तीय प्रोत्साहन प्रदानाय अनुमतिः प्रदत्ता। रक्षामन्त्रालयस्य अनुसारम् एशिया पैरा क्रीडासु च स्वर्ण पदक विजेतृभ्यः प्रत्येकं क्रीडकाय 25 लक्षं, रजत पदक विजेतृभ्यः 15 लक्षं, कांस्य पदक विजेतृभ्यश्च 10 लक्षं रूप्यकाणि प्रदास्यन्ते। मन्त्रालयेन उक्तं यत् प्रथमवारं सशस्त्र बलकर्मिभ्यः प्रदेयं वित्तीय प्रोत्साहनं तान् ओलम्पिक क्रीडासु भद्रप्रदर्शनाय प्रेरयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः गुजराते सपाद 250 रूप्यकाणां नैकासां विकासपरियोजनानां लोकार्पणं करिष्यति, आधारशिलां च स्थापयिष्यति। तासु स्वास्थ्य, परिवहन, सौरोर्जा, प्राकृतिकेन्धन, पर्यटन च समेत्य नैकाः महत्वपूर्णपरियोजनाः सम्मिलिताः सन्ति। प्रधानमन्त्री ओखा बेट द्वारका क्षेत्रयोः मध्ये निर्मितस्य सुदर्शन सेतुम् अपि उद्घाटयिष्यति। प्रधानमन्त्री वाडिनार राजकोट ओखा राजकोट जेतस्लर सोमनाथे च पाइपलाइन परियोजनानां जेतास्लर वांसजालिया इत्यत्र रेल विद्युतीकरण परियोजनाम् अपि उद्घाटयिष्यति। सममेव श्री मोदी राज्ये नवीकरणीयोर्जसः उत्पादनं समेधितुं 300 ऊर्जा परियोजनानाम् आधारशिलां च स्थापयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः 11 वादने आकाशवाणी इति अन्तर्जालीय पटले मन की बात कार्यक्रम माध्यमेन जनैः साकं स्वविचारान् प्रकटयिष्यति। कार्यक्रमोऽयं मासिक रेडियो कार्यक्रमस्य 10,100तमः प्रभागः वर्तते। कार्यक्रमोऽयम् आकाशवाणी दूरदर्शनयोः अन्तर्जालीय पटले प्रसारयिष्यते। एतदतिरिच्य कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालीय वेब फलकं समेत्य न्यूज़ ऑन एआईआर मोबाइल ऐप इति तन्त्रांशे अपि उपलब्धः भविष्यति। असम सर्वकारेण गतदिने 35-उत्तर-1990 वर्षस्य असम मुस्लिम विवाह तलाक पंजीकरणाधिनियमः निरसनाय निर्णयः स्वीकृतः। राज्यस्य पर्यटन मन्त्री जयंत मल्ला बरुआ अवोचत् यत् इदानीम् अस्य अधिनियमस्य माध्यमेन मुस्लिम विवाह तलाक इत्यनयोः पंजीकरणं नैव भवितुं शक्नोति। असम सर्वकारः क्षतिपूर्तये पुनर्वासाय च एकवारं 2 लक्ष रूप्यकाणि प्रदास्यति। अत्रान्तरे राज्यस्य मुख्यमंत्री हिमंत बिस्व शर्मा एकस्मिन् सामाजिक सञ्चारपटले अवोचत् यत् बाल विवाह निवारणस्य दिशि अयं महत्वपूर्णः पदक्षेपः वर्तते। पुरुषाणां हॉकी प्रो लीग इति स्पर्धा मालिकायाम् अद्य ओडिशायाः बिरसा मुंडा क्रीडाङ्गणे भारत ऑस्ट्रेलिया दलयोः स्पर्धा भविष्यति। एषा स्पर्धा सायं 7:30 वादने आरप्स्यते। अस्यां स्पर्धा मालिकायाम् अंकतालिकायां भारतीय दलं चतुर्थक्रमे, ऑस्ट्रेलिया दलं च द्वितीयक्रमे विद्यते। भारत इंग्लैंड दलयोः मध्ये अनुवर्तमानायाः क्रिकेट निकष श्रृंखलायाः चतुर्थ स्पर्धाम् अद्य द्वितीयदिने क्रीडावसानं यावत् भारतेन प्रथमपार्यां 7 क्रीडकानां हानौ 19,200 धावनाङ्काः समर्जिताः। इतः प्राक् इंग्लैंड प्रथमपार्यये 53-300 धावनाङ्काः निर्मिताः। इति वार्ताः।